శ్రీ శారదాదేవి ప్రార్థనా పఠిస్తున్నవారు బాలసుబ్రహ్మణ్యం కలవలపల్లి నమస్తే శారదే దేవి కమీరపురవాసిని ప్రాథయే నిత్యం విద్యాదాన या श्रद्धा धारणा मेधा वाग्देवी विधिवल्लभा भक्तजिह्क्वाग्रसदना स्यमाधिगुणदायिनी नमामि यामिनी नाथलेखालङ्कृतकुन्तलाम् भवानीं भव सन्ताप नदीं भद्रकाल्यै नमो नित्यं सरस्वत्यै नमो नमः वेदवेदाङ्ग वेदान्तविद्या स्थानेभ्य एव च ब्रह्मस्वरूपा परमा ज्योतिरूपा सनातनी सर्वविद्यातिदेवी या तस्यै वाण्यै नमो यया विना जगस्सर्वं शस्वज्जीवन्मृतं भवेत् ज्ञानादिदेवी या तस्यै सरस्वत्यै नमो नमः यया विना जगस्सर्वं मोकम् उन्मत्तवत्सदा या देवी वागद अधिष्ठात्री तम्य नमो नमः